साधु जातु सरसिजोदर श्रीमुषादृशा सुरतनाथ ते अशुल्कदासिका वरदनिघ्नतो देह किं वदा विष्णुराप्यया व्यालराक्षसा वर्षमारुता द्वैद्युतानला वृषभयात्मजा दृश्यतो भया वृषभते वयं रक्षितामो न खलु गोपिकानन्दनो भवान् अखिलदेहिनामन्तरात्मजो विघ्नसार्जितो विश्ववृत्तये सखौ देवान् सात्वतां कुले विरचिताभयं वृष्णिधूर्यते चरणमीयुषां संस्तुतेर्भयात् करसरोरुहं कान्तकामदं शिरसि देहिना श्रीकरग्रहं व्रजजनार्तिहं वीरयोषितां निजजनस्मयध्वंसनस्मित भज सखे भवत्किङ्करिस्मनो जलरुहाननं चारुदर्शय प्रणतदेहिनां पापकर्षणं तृणचरानुगं श्रीलिखेतनं फणिफलार्पितं ते पदाम्बुजं कृकुचैषुना कृन्दिरुच्चयम् मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करीक्षणं विधिकरीरिमालीलमीयति अधनसीधुना प्राययस्वनः तव कथामृतं तप्तजीवनम् अभिविलीलितं कल्मषापहम् श्रवणमङ्गलं श्रीमदाततं भूरि गृह्णन्ति ते भूरिता जनाः प्रहसितं प्रिय प्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलं रहसि संविदो यामिति स्पृशा कुहकनो मना क्षोभयन्ति चलसि यद्व्रजा चारयन् पशून् हरिणसुन्दरं नाथते पदं शिलतृणाङ्कुरैः श्रीदतीतिना कलिलतामनकान्तगच्छति दिनपरीक्षये नीलकुन्तलैः वनरुहाननं बिभ्रतार्थं घनरजस्वलं दर्शयन्मुहुर् मनसि न स्मरं पीडयच्छसि कामदं पद्मजार्चितं धरणिमण्डलं देयमापदि चरणपङ्कजं शन्तमञ्च ते रमणनस्तने स्मर्पयाधियम् सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इतररागविस्मारणं नृणां वितरवीरनस्ते धरामृतम् अटति यद्भवानन्दिकारणं त्रुटियुगायते त्वामपश्यताम् कुटिलकुन्तलं श्रीमुखं च ते जडौदीक्षतां पक्ष्मकृदृशां पतिसुतां वयो भ्रातृबान्धवान् अतिविलङ्घ्यते तच्छुतागताः गतिविदस्तवोद्गीतमोहितां हितवयोषिता कस्त्यजेन्निशिः रहस्य संविदं रुच्छयोदयं प्रासिताननं प्रेमवीक्षणं
बृहद्श्रियो ईक्षधामते मूलते स्पृहा मह्यते मना व्रजभवोपसां व्यक्तिगङ्गते वृजनहन्त्रलं विश्वमङ्गलम् त्यजमनाचलस्त्वस्पृहात्मना स्वजनहृद्रुजां यन्निषूदनं यत्ते सुजातचरणां पुरुहस्तनेषु भीताशनै प्रियदधीमहि कर्कशेषु तेनाटवी मनसि तन्व्यथते न किंस्वित् कूर्तादिर्भ्रमति धीर्भवनाशाना। इति श्रीमद्भागवते महापुराणे संहितायां दशम